कात्यायन्यै नमः कामाक्ष्यै नमः ॐ श्यामलायै नमः ॐ भुवनेश्वर्यै नमः शारदायै नमः ॐ गौर्यै नमः महालक्ष्म्यै नमः विद्यायै नमः ॐ आधारशक्त्यै नमः ॐ निर्गुणायै नमः निराकारायै नमः ॐ सर्वगर्भविमर्दिन्यै नमः महामात्रे नमः अप्रमेयायै नमः मन्थिरूपायै नमः शाङ्कर्यै नमः शास्त्रायै नमः शास्त्रमयायै नमः ब्रह्मणे नमः वेदप्रियायै नमः ब्राह्मणप्रियायै नमः ॐ महाश्मशाननिलयायै नमः श्रियै नमः सूक्ष्मायै नमः नित्यानन्दायै नमः सर्वज्ञानप्रदायै नमः सूर्यमण्डलमध्यस्थायै नमः चन्द्रमण्डलमध्यस्थायै नमः जगन्मात्रे नमः विश्वात्मने नमः बालायै नमः हेमाद्रिजायै नमः अंबिकायै नमः नित्यायै नमः वेदान्तलक्षणायै नमः मुनिसंसेव्यायै नमः ॐ मङ्गलायै नमः ॐ मन्त्राराध्यायै नमः सत्यै नमः सौभाग्यदायिन्यै नमः कल्याण्यै नमः त्रिपुरायै नमः अपर्णायै नमः अप्रमेयायै नमः विरजायै नमः आर्यायै नमः ह्रीङ्कार्यै नमः प्रणवार्थस्वरूपिण्यै नमः मातृकायै नमः सीतांशुकृतशेखरायै नमः अमृतेश्वर्यै नमः हिरण्मयै नमः वेदवेद्यायै नमः ब्रह्मादिजनन्यै नमः सत्यायै नमः शुद्धायै नमः परममङ्गलायै नमः चञ्चलायै नमः विश्वमात्रे नमः कमलासनायै नमः भक्तवत्सलायै नमः शुभलक्षणसम्पन्नायै नमः सात्विकायै नमः ज्येष्ठमयै नमः नन्दस्मितायै नमः सच्चिदानन्दलक्षणायै नमः कालरूपायै नमः महाशक्त्यै नमः कलानिधये नमः मधुप्रियायै नमः वाग्देव्यै नमः विशालाक्षायै नमः संविदे नमः ॐ भक्तरक्षायै नमः ॐ नित्ययौवनायै नमः कामकोटिपीठस्थायै नमः आनन्दपूरितायै नमः महामङ्गलनायकायै नमः सावित्र्यै नमः
नमः ॐ देव्यै नमः सत्यै नमः ॐ जयायै नमः ॐ आर्यायै नमः ॐ अक्षयफलप्रदायै नमः सर्वतन्त्रमयै नमः